vaishanti rutapra sachirya yasama shadha madhu bhakshayanti tana apashagyasya na bhavandu tanno vishve upashrunvandu devah tadashadha abhidhayandu yajnyam tannakshatram rathadam pashubhyah krishir vrishtir yajamanaya kalpatam शुभ्राः कन्यायुवतयः सुपेशसः कर्मकृतः सुकृतो वीर्यावतीः विश्वान् देवान् हविषा वर्धयन्ति अषाढाः काममुपयान्तु यज्ञम् शतमानं भवति शतायुः पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति हरिः शरणागत वत्सला सर्वसुलभा पुरुषोत्तमाना चेति पूजकै कोनवैया पुरुषोत्तमाना चेति पूजकै कोनवैया शरणागत वत्सला सर्वसुलभा సంచిలో పెట్టి కట్టేదా